श्रीगुरुभ्यो नमः। वागीशाद्या सुमनसः सर्वार्थानाम् उपक्रमे यन्नत्वा कृतकृत्या स्युः तन्नमामि गजाननम्। नमः सर्वेभ्यः। मम नाम निवेदिता। अहम् अगस्त्यगुरुकुले संस्कृतं पाठयामि। दिनेऽस्मिन् एकं विशिष्टं शिक्षणप्रकल्पं परिचाययितुम् इच्छामि। शिक्षणप्रकल्पोऽयम् अगस्त्यगुरुकुलम् इति नाम्ना व्यपदिश्यते। अत्र च सांस्कृतिकशिक्षणं प्रदीयते, अर्थात् तत् शिक्षणं संस्कृताधारितं संस्कृत्याधारितं च भवति। एतच्च अगस्त्यगुरुकुलं 19-2000 वर्षे आरब्धम्। संस्कृतशिक्षणं प्राप्तव्यम् इति अस्याः संस्थायाः उद्देश्यम्। अतः अत्र सकलमपि शिक्षणं संस्कृतमाध्यमेन एव प्रदीयते। विशेषेण अत्र वर्षत्रयप्रभृति छात्राः अध्ययनं कुर्वन्ति। संस्कृतभाषायां विद्यमानं ग्रन्थराशिं वयं सुखतया अवगन्तुं शक्नुमः। पुनश्च प्राचीनग्रन्थसमुदायः संस्कृते एव वर्तते। अतः अवश्यम् अस्माभिः नितान्तं संस्कृतं पठनीयमेव। एवं रूपेण अगस्त्यगुरुकुलं संस्कृतस्य तथा संस्कृत्याः च पुनरुज्जीवने तथा च बोधने बद्धकटी वर्तते सदा। धन्यवादः।